इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वामहवे प्राह मनुविक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तप सकेवायं मया देव्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं वेदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतत् विचारीयाम् प्रमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि तत्त्वं वेत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया गोपाला गोपी
गीता